ब्रह्मर्षि यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने गुरवः प्रणम्यन्ते। नमस्कारः। तर्हि ह्यः मया एतद् प्रतिपादितमासीत् यत् व्युत्पत्तिवादस्य या प्रथमा पङ्क्तिर्भवति शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते, तस्यां पङ्क्तौ एकत्वम् अपरत्वं च एकत्वस्य कुत्र अन्वयः भवति, अपरत्वस्य च कुत्र अन्वयः भवति, तत्र विकल्पत्रयं समुपस्थापितम् आसीत्। प्रथमः विकल्पः आसीत् एकत्वं पदे अन्वेति, तथा च अयमर्थः भवति एकं यत् पदं तदर्थानुयोगिकः, अपरं यत् पदं तदर्थप्रतियोगिकः यः संसर्गः सः संसर्गमर्यादया भासते। अनया रीत्या यदा व्याख्यानं कृतं तदा एव पदस्थले दोषः समायाति, यतो हि एव पदस्यैव पदार्थद्वयं भवति, अन्ययोगः व्यवच्छेदश्च, द्वयोर्मध्ये कश्चन संसर्गः संसर्गमर्यादया भासते। परन्तु यथा विकल्पः प्रतिपादितः तया रीत्या तत्र अन्ययोग व्यवच्छेदयोर्मध्ये भासमानः संसर्गः संसर्गमर्यादया नैव भासितुमर्हति। अतएव प्रथमः विकल्पः समुचितः न भवति। द्वितीयः विकल्पः आगतः, एकः यः पदार्थः तदनुयोगिकः, अपरः यः पदार्थः तत्प्रतियोगिकः यः संसर्गः सः संसर्गमर्यादया भासते। अनया रीत्या यदा विवेचनं कृतं, व्याख्यानं कृतं, तदा एव पदस्थले दोषो न भवति, यतो हि तत्र इदं कारणं यत् एव पदस्थले एकः पदार्थः भवति अन्ययोगः, अपरः पदार्थः भवति व्यवच्छेदः, द्वयोरन्तरा कश्चन संसर्गः यदि भासते तर्हि तस्य संसर्गमर्यादया भाने किमपि काचिदपि समस्या न भवति। कुतः? यतो हि एक पदार्थानुयोगिकः अपर पदार्थ प्रतियोगिकः अयं संसर्गः भवति। परन्तु अनया रीत्या यदा परिष्कारः क्रियते तदा नीलो घटः इत्यत्र भासमानस्य अभेद संसर्गस्य संसर्गमर्यादया भानं न भवेत्। कुतो भानं न भवेत्? तत्र कारणमिदं यत् अत्र एकः यः पदार्थः नीलपदार्थः, अपरः यः पदार्थः घटपदार्थः, एवं रीत्या धर्तुं नैव शक्यते। यतो हि अपरत्वं नाम एकपदेन यः धृतः अस्ति, एक इति कृत्वा यः धृतः अस्ति, तद् भिन्नः यः भवति स एव अपरपदेन धर्तव्यः। यथा अन्ययोग व्यवच्छेदेन भिन्नः भवति, अन्ययोगेन भिन्नः भवति व्यवच्छेदः, तर्हि तत्र अन्ययोगः इति एकः पदार्थः, व्यवच्छेद इति अपरः पदार्थः।
द्वयोरन्तरा कश्चन संसर्गः संसर्गमर्यादया भासितुं शक्नोति। परन्तु अत्र नीलो घटः इत्यत्र एकः यः पदार्थः नीलपदार्थः, नीलपदार्थात् भिन्नः घटपदार्थः न भवति। नीलघटयोस्तादात्म्यात्, नीलघटयोरभेदात्। अतएव एकपदार्थानुयोगिकः अपरपदार्थप्रतियोगिकः। वस्तुतः एकपदार्थ इति पदेन घटपदार्थः धर्तव्यः, विशेष्यभूतः पदार्थः धर्तव्यः। अपरपदार्थ इत्यनेन विशेषणभूतः पदार्थः धर्तव्यः। तर्हि एकपदार्थः घटपदार्थः, घटपदार्थानुयोगिकः। तद्भिन्नः अपरपदार्थः नीलपदार्थः नैव धर्तुं शक्यः, यतोहि नीलपदार्थः घटपदार्थात् पृथक् न भवति, भिन्नः न भवति। अतएव एकपदार्थानुयोगिकः अपरपदार्थप्रतियोगिकः संसर्गः अयम् अभेदरूपः संसर्गः न भवति। तर्हि तस्य संसर्गमर्यादया भानं नैव सम्भवति। तर्हि एतद्दोषद्वयं समाधातुं तृतीयः पन्थाः आविष्कर्तुं शक्यः। सः पन्थाः भवति एकं यत् पदार्थतावच्छेदकम्, अर्थात् एकत्वं कुत्र अन्वेति न इदानीम्, इदानीम् एकत्वं पदार्थतावच्छेदके अन्वेति। तर्हि एकं यत् पदार्थतावच्छेदकं तदवच्छिन्नानुयोगिकः, पुनश्च अपरं यत् पदार्थतावच्छेदकम्, अपरं पदार्थतावच्छेदकं नाम एक पदार्थतावच्छेदकत्वेन यः धर्मः धृतः, तद्धर्म भिन्नः यः धर्मः, स धर्मः अपर पदार्थतावच्छेदक रूपेण धर्तव्यः। तदवच्छिन्न प्रतियोगिकत्वं यदि आयाति संसर्गे, तर्हि सः संसर्गः संसर्गमर्यादया भासते। अनया रीत्या यदि विवेचनं क्रियते तर्हि पूर्वोक्त स्थलद्वये समस्या नास्ति। कुतः स्थलद्वये समस्या नास्ति? तत्र इदं कारणं स्पष्टतया अवगन्तुं शक्यते। एव पदार्थस्थले, एव पदस्थले एकं यत् पदार्थतावच्छेदकम् अन्ययोगत्वं, तद्भिन्नं पदार्थतावच्छेदकं व्यवच्छेदत्वं। किं वा, वस्तुतः एकं यत् पदार्थतावच्छेदकम् इति रीत्या व्यवच्छेदत्वं ग्राह्यं, यतोहि व्यवच्छेदस्य विशेष्यता भवति। तर्हि एकं यत् पदार्थतावच्छेदकं व्यवच्छेदत्वं तद्भिन्नः यः धर्मः, अन्ययोगत्वं तदवच्छिन्न प्रतियोगिकः संसर्गः संसर्गमर्यादया भासते, तत्र काचित् समस्या न भवति। तथैव नीलो घटः इत्यत्रापि नीलपदार्थः घटपदार्थः यद्यपि अभिन्नः भवति, परन्तु घटपदार्थतावच्छेदकी भूतः धर्मः भवति घटत्वं, नीलपदार्थतावच्छेदकी भूतः धर्मः भवति नीलत्वं। तर्हि घटत्वम् एकपदार्थतावच्छेदक धर्मरूपेण धृतं, तदवच्छिन्नानुयोगिकः, अथ च घटत्वभिन्नः यः धर्मः नीलत्वं, तदवच्छिन्न प्रतियोगिकः यः संसर्गः अभेदरूपः संसर्गः, सः संसर्गमर्यादया भासते, काचित् समस्या नास्ति। तर्हि अनया रीत्या एतत् स्थलत्रयेपि काचित् समस्या नास्ति, परन्तु अनया रीत्या परिष्कारे विहिते राजराजः इत्यत्र समस्या भवेत्। कुतः? तत्र राजराज इति पदेन राजस्वामी राजा बोध्यते, तथा च राज एकः राजपद, एकं राजपदं भवति, द्वितीयं राजपदं भवति। द्वितीय राजपदोपस्थाप्यः यः अर्थः, सः अर्थः अनुयोगीभूतः। प्रथम राजपदोपस्थाप्यः यः अर्थः, सः प्रतियोगीभूतः। तथा च
एक पदार्थतावच्छेदकावच्छिन्नानि यौगिकः अपर पदार्थतावच्छेदकावच्छिन्न प्रतियोगिकः संसर्गः संसर्गमर्यादया भासते इति यत्र समागतमस्ति। परन्तु राजत्वावच्छिन्नानि यौगिकः यः संसर्गः सः राजत्व भिन्न धर्मावच्छिन्न प्रतियोगिकः न भवति। उभयत्रापि राजत्वस्यैव धृतत्वात्। अतएव राजराजः इत्यत्र यः संसर्गः भासते राजप्रतियोगिकः राजानुयोगिकः यः संसर्गः भासते सः संसर्गः संसर्गमर्यादया भासितुं नैव शक्यः। तर्हि एषा समस्या अत्र समागता भवति। इमां समस्यां समाधातुम् अत्र एवं क्रियते यत् एवं स्पष्टं भवति यत् एकत्वं यदि पदे अन्वेति तदानीमपि दोषनिष्कृतिर्न भवति, यदि पदार्थे अन्वेति तदानीमपि दोषनिष्कृतिर्न भवति। यदि तु पदार्थतावच्छेदके अन्वेति तदानीमपि दोषनिष्कृतिर्न भवति। तर्हि किं कर्तव्यम्? तर्हि एवम् उच्यते यत् वस्तुतः अत्र यद् एकपदं प्रयुक्तमस्ति अपरपदं प्रयुक्तमस्ति तस्य किमपि विशिष्टं प्रयोजनम् अस्ति। अर्थात् तस्य यः अर्थः बोधनीयः तम् अर्थं बोधयितुम् अस्य परिष्कारः कश्चन कर्तव्यः। सः परिष्कारः कीदृशः भवति? उपस्थितीय विशेष्यता विशिष्टः संसर्गः संसर्गमर्यादया भासते। उपस्थितीय विशेष्यता, उपस्थितीय विशेष्यता नाम पदज्ञानानन्तरं जायमानाया पदार्थोपस्थितिर्भवति तादृश पदार्थोपस्थितिया विशेष्यता धर्तव्या। तादृश विशेष्यता धर्तव्या। तर्हि अत्र सम्बन्धद्वयं निवेश्यते। एकः सम्बन्धः भवति स्वप्रयोज्य विशेष्यता निरूपकः। स्वप्रयोज्य विशेष्यता निरूपकः। अपरः सम्बन्धः भवति स्वानिरूपित विषयता प्रयोज्य प्रकारता निरूपकः। तथा च अयमर्थः समायाति यत् उपस्थितीय विशेष्यता विशिष्टः संसर्गः संसर्गमर्यादया भासते। वैशिष्ट्यं च स्वप्रयोज्य विशेष्यता निरूपकत्व अथ च स्वानिरूपित विषयता प्रयोज्य प्रकारता निरूपकत्व। तथा च अयमर्थः समायाति। पश्यतु, एकत्र अस्य समन्वयः कर्तव्यः। तत्र प्रथमं ईदृशं स्थलं ध्रियते नीलो घटः इति। नीलो घटः इत्यत्र नीलप्रकारकः अभेदसंसर्गकः घटविशेष्यकः शाब्दबोधः जायते। अवगतं वा? तर्हि अत्र घटविशेष्यतः विशेष्यकः संसंबन्धः अथ च नीलप्रकारकः संबन्धः संसर्गमर्यादया भासते। अर्थात् एवं पश्यतु, घटपदात् घटस्य उपस्थितिः संजाता। घटपदात् कीदृशस्य घटस्य उपस्थितिः संजाता? घटत्व विशिष्टस्य घटस्य उपस्थितिः संजाता। नीलपदात् नीलत्व विशिष्टस्य नीलस्य उपस्थितिः संजाता। तर्हि उपस्थितीय विशेष्यता धृता घटनिष्ठा घटपदजन्या विशेष्यता।
घटपदजन्या या उपस्थितिः तादृशोपस्थिति या घटनिष्ठा या विशेष्यता सा विशेष्यता अत्र धृता। विशेष्यता निरूपकत्वं कुत्र विद्यते? अभेद संसर्गे विद्यते। यतो हि विशेष्यतायाः निरूपकः संसर्गः अस्ति अभेद संसर्गः। केन संबंधेन घटः तत्र ज्ञाने शाब्दबोधे विशेष्य भवति? तस्मिन् ज्ञाने घटः अभेद संबंधेन विशेष्य भवति। यतो हि घटे अभेद संबंधेन नीलः भासते, तर्हि घटः अभेद संबंधेन विशेष्य भवति। तर्हि विशेष्यता निरूपकत्वं कुत्र विद्यते? अभेद संसर्गे। तर्हि एकः सम्बन्धः आगतः। अपरः कः सम्बन्धः अस्ति? स्वानिरूपित या विशेष्यता विषयता। स्व नाम उपस्थितीय विशेष्यता, उपस्थितीय विशेष्यता अनिरूपिता या विषयता। तर्हि घटनिष्ठा या उपस्थिति या विशेष्यता तादृशी विशेष्यतया निरूपिता भवति घटत्वनिष्ठा प्रकारता। नीलनिष्ठा या विशेष्यता भवति सा विशेष्यता घटनिष्ठ विशेष्यतया अनिरूपिता भवति। नीलः कुतः शाब्दबोधे प्रकारीभूय भासते? तत्र कारणमिदं भवति, तत्र प्रयोजकमिदं भवति यत् नीलपदात् नीलत्व विशिष्टस्य नीलस्य उपस्थितिः संजाता। नीलपदात् नीलत्व विशिष्टस्य नीलस्य उपस्थितिः संजाता, अतएव नीलः तत्र घटे प्रकारीभूय भासते। तर्हि किं जातम्? उपस्थिति या घटनिष्ठा विशेष्यता, ता विशेष्यतया अनिरूपिता या विषयता घट नीलनिष्ठा विशेष्यता, तादृश विशेष्यता प्रयोज्या प्रकारता विद्यते नीले। तादृश प्रकारता निरूपकत्वमस्ति अभेद संसर्गे। अतएव अत्र अभेदः संसर्ग मर्यादया भासते। तथैव एव पदस्थलेपि अवगन्तुं शक्यते। तत्र एव पदात् व्यवच्छेदस्य उपस्थितिः संजाता पृथक्तया, अन्ययोगस्य उपस्थितिः संजाता पृथक्तया। तर्हि व्यवच्छेदः यदा उपस्थितः तर्हि व्यवच्छेदत्व प्रकारक व्यवच्छेदस्य उपस्थितिः संजाता। तथा च उपस्थिति विशेष्यता विद्यते व्यवच्छेदनिष्ठा विशेष्यता। तादृश विशेष्यता प्रयोज्या विशेष्यता विद्यते व्यवच्छेदनिष्ठा शाब्दबोधीया विशेष्यता। तादृश विशेष्यता निरूपकत्वं विद्यते अन्ययोग व्यवच्छेदयोर्मध्ये विद्यमाने संबंधे। अथ च व्यवच्छेदनिष्ठा या उपस्थिति या विशेष्यता, तादृश विशेष्यता अनिरूपिता या विषयता, सा विषयता विद्यते अन्ययोगनिष्ठा या विशेष्यता। तया विशेष्यतया प्रयोज्या प्रकारता भवति शाब्दबोधीया अन्ययोगनिष्ठा प्रकारता। तादृश प्रकारता निरूपकत्वं विद्यते अन्ययोग व्यवच्छेदयोर्मध्ये विद्यमाने संबंधे। तथा च किमागतं? सम्बन्धद्वयमपि अत्र समागतम्। अतएव अत्र काचित् समस्या नास्ति। अथ च राजराजः इत्यत्रापि काचित् समस्या न विद्यते। तत्र किं कारणं? तत्र इदं कारणं भवति यत् द्वितीयं यत् राजपदं विद्यते तेन राजपदेन यस्य राज्ञः उपस्थितिर्भवति तत्र विशेष्यता विद्यते। उपस्थिति या विशेष्यता विद्यते
द्वितीय राजपदोपस्थाप्ये राज्ञी तत्र उपस्थितीय विशेष्यता प्रयोज्या विशेष्यता विद्यते पुनः तत्र राजपदार्थे शाब्दबोधीया विशेष्यता तथा च उपस्थितीय विशेष्यता प्रयोज्य विशेष्यता निरूपकत्वं संबंधे समागत स्वस्वामी भाव संबंधे समागत अथ च सा या उपस्थितीया विशेष्यता तादृश विशेष्यता अनिरूपिता या विषयता सा विषयता विद्यते द्वितीय राजपदार्थ नाम प्रथमतया यह यद् राजपदं प्रोक्तमस्ति तस्तेन राजपदेन उपस्थितिर्या भवति सा तादृश उपस्थिति या विषयता विद्यते राजपदार्थे तादृशा विषयता भवति विशेष्यताख्या विषयता तादृश विशेष्यता प्रयोज्या प्रकारता विद्यते राजपदार्थे शाब्दबोधीय राजपदार्थे तादृश प्रकारता निरूपकत्वम् आयाति स्वस्वामी भाव रूपे संबंधे अतएव सह संबंधः संसर्ग मर्यादया भासते काचित् समस्या नास्ति। तर्हि अनया रीत्या अस्य एकत्वं कुत्र अन्वेति अपरत्वं कुत्र अन्वेति इति अयं यः प्रश्नः सः प्रश्नः अनया रीत्या समाहितः भवति। तथा च अस्य अयम् अभिप्रायः भवति यत् उपस्थितीय विशेष्यता प्रयोज्या या विशेष्यता उपस्थितीय विशेष्यता विशिष्टः संसर्गः संसर्ग मर्यादया भासते इति अभिप्रायः। उपस्थितीय विशेष्यता विशिष्टः संसर्गः संसर्ग मर्यादया भासते। पुनश्च तत्र संबन्धद्वयं निवेशितं तथा च स्वप्रयोज्य विशेष्यता निरूपकत्वम् एकः संबन्धः भवति अपरः संबन्धः भवति स्व अनिरूपित विषयता प्रयोज्य प्रकारता निरूपकत्वम्। तर्हि एतादृश संबद्धद्वयेन यः संसर्गः उपस्थितीय विशेष्यतया विशिष्टः भवति तादृश संसर्गनिष्ठाया प्रकारता सा प्रकारता तादृश संसर्गनिष्ठाया विषयता सा विशेष्यता आकांक्षा प्रयोज्या भवति। अर्थात् तादृशः संसर्गः संसर्ग मर्यादया भासते इति रीत्या यः प्रथमा पंक्तिरासीत् ग्रन्थस्य शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः संसर्ग मर्यादया भासते तस्याः पंक्तेः अयम् अनया रीत्या अर्थः अवगन्तुं शक्यः। पुनरिदानीं तस्य अनया रीत्या अयम् अर्थः अवगन्तुं शक्यः। तर्हि अग्रे तावत् तत्र इदम् अवगन्तव्यं यत् सम्बन्धाः केवलम् एक एव सम्बन्धः तत्र विद्यते इति न अपि तु तत्र अनेके सम्बन्धाः सन्ति बहवः सम्बन्धाः तत्र सन्ति। कदाचित् अभेदरूपः संसर्गः भासते कदाचित् तु प्रतियोगित्वरूपः कदाचित् अनियोगित्वरूपः कदाचित् आधेयत्वरूपः। तर्हि अनया रीत्या तत्र सम्बन्धानां संख्या परिगणिता नास्ति। अनेके सम्बन्धाः शाब्दबोधे संसर्गमर्यादया भासन्ते यथा आकांक्षा भवति तया रीत्या तेषां सम्बन्धानां शाब्दबोधे भानं भवति। तथा च अत्र या प्रथमा पंक्तिः एवं रीत्या समाहिता शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः
संसर्गमर्यादया भासते। तर्हि अत्र अहं चिन्तयामि तत्र काचित् समस्या न भवेत्। इदानीं तावत् अनेके सम्बन्धाः भवन्ति। तान् सम्बन्धान् ग्रन्थकारः नाम्ना निर्दिशति। स च क्वचित् अभेदः। अयं सम्बन्धः अर्थात् स च सम्बन्धः नाम एकपदार्थानुयोगिकः अपरपदार्थप्रतियोगिकः संसर्गमर्यादया भासमानः सम्बन्धः। क्वचित् तु अभेदरूपः सम्बन्धः भवति, क्वचित् तु अभेदातिरिक्तः। तदतिरिक्तः नाम अभेदातिरिक्तः भेदात्मकः सम्बन्धः भवति। कः सम्बन्धः भवति? आधाराधेय प्रतियोग्यनुयोगी विषय विषयी भावादिः। अत्रापि एवं प्रोक्तं यत् कुत्रचित् सः सम्बन्धः भवति आधाराधेय भावरूपः, क्वचित् तु सः सम्बन्धः भवति प्रतियोग्यनुयोगी भावरूपः, क्वचित् तु सः सम्बन्धः भवति विषय विषयी भावरूपः। अत्रापि कश्चन प्रश्नः समुपस्थितः भवति। यदा भवान् वदति यत् अत्र सम्बन्धः संसर्गमर्यादया भासते, तर्हि कोऽयं सम्बन्धः संसर्गमर्यादया भासमानः भेदरूपः सम्बन्धः? किमयं सम्बन्धः विषय विषयी भावादिरूपः भवितुमर्हति वा? यतोहि नैयायिकानां नये प्रतियोग्यनियोगी भावरूपः सम्बन्धः न भवति, विषय विषयी भावरूपोऽपि सम्बन्धो न भवति, तथैव आधाराधेय भावरूपोऽपि सम्बन्धः न भवति। नैयायिकानां रीत्या आधारता सम्बन्धः भवेत्, आधेयता वा सम्बन्धः भवेत्, प्रतियोगिता वा सम्बन्धः भवेत्, अनुयोगिता वा, विषयिता वा सम्बन्धः भवेत्, विषयता वा। तर्हि अत्र ग्रन्थकृता गदाधर भट्टाचार्येण किम् अभिप्रेतमस्ति? तत्र केचन एवं वदन्ति यद् वैयाकरणादीनां नये प्रतियोग्यनियोगी भावादीनां विषय विषयी भावादीनां आधाराधेय भावादीनां सम्बन्धता स्वीकृता अस्ति, तद् अनुसृत्यैव अत्र ग्रन्थकृता एतेषां सम्बन्धता प्रतिपादिता। परन्तु अयम् अर्थस्तु सम्यक् न प्रतिभाति, यतोहि गदाधर भट्टाचार्यः नैयायिकः भवति। सः यदि कञ्चन ग्रन्थं लिखति चेत् तर्हि न्यायदिशा एव सः पदार्थान् प्रस्तौति इति स्वीकर्तव्यः। तर्हि न्यायदिशा अस्य अर्थः अवगन्तव्यः। सः अर्थस्तु एवमेव भवति यत् कुत्रचित् आधारता सम्बन्धः, आधाराधेय भावरूपः सम्बन्धः नाम आधार भावरूपः सम्बन्धः, आधेय भावरूप सम्बन्धः, प्रतियोगी भावरूप सम्बन्धः अर्थात् प्रतियोगिता रूपः सम्बन्धः, अनुयोगी भावरूप सम्बन्धः, अनुयोगिता रूपः सम्बन्धः, तथैव विषयिता रूपः विषयता रूपश्च सम्बन्धः अनया रीत्या अत्र अवगन्तव्यः। पुनश्च केवलम् इमे एव सम्बन्धाः भवन्ति इति न, अपितु इतोपि अधिकाः सम्बन्धाः भवितुमर्हन्ति। अत एव आदिपदमपि तत्र निविष्टम्। तथा च इमे सम्बन्धाः संसर्गमर्यादया भासन्ते। तर्हि एवम् अवगन्तुं शक्यते यत् एतेषु सम्बन्धेषु अभेदरूपः सम्बन्धः एकः भवति, अन्ये सम्बन्धाः अभेदातिरिक्ताः सम्बन्धाः भवन्ति, ते तु बहवः सम्बन्धाः भवन्ति। अत एव सूचीकटाः न्यायेन यथा यदि द्वौ जनौ लौहकारं प्रति गच्छतः, एकस्तु सूचीं निर्मापयितुं गच्छति, अपरस्तु कटाहं निर्मापयितुं, तर्हि सः लौहकारः प्रथमं सूचिकां निर्माति,
अनन्तरं तु कटाहं निर्माति। तथैव अभेदरूपः सम्बन्धः लघुभूतः, एकः सम्बन्धः, तत्र भेदाः न सन्ति, विस्तारः तत्र तथा न भवति। अत एव अभेदात्मकः सम्बन्धः प्रथमं प्रतिपाद्यते, विविच्यते। तर्हि कः सम्बन्धः, कुत्र अभेदरूपः सम्बन्धः भासते? अत्रापि कश्चन नियमः अस्ति। तं नियमं गदाधर भट्टाचार्यः प्रतिपादयति। अभेदश्च प्रातिपदिकार्थे स्वसमान विभक्तिकेन स्वाव्यवहित पूर्ववर्तिना च पदेन उपस्थापितस्यैव संसर्ग मर्यादया भासते। अत्र नियमः कृतः। सर्वत्र अभेदस्य संसर्ग मर्यादया भानं न भवति। कुत्र संसर्ग मर्यादया भानं भवति? यतोहि अत्र इदं प्रोक्तं संसर्ग मर्यादया भासते। केयं संसर्ग मर्यादा, केयं संसर्ग मर्यादा। संसर्ग मर्यादा नाम आकांक्षा एव संसर्ग मर्यादा भवति। एकं पदं यदस्ति, अपरं पदं यदस्ति, द्वयोः पदयोः काचित् आकांक्षा भवति। सा आकांक्षा नैव केनचिदपि पदेन शान्ता भवति, अपितु तेनैव विशिष्टेन पदेन शान्ता भवति। तेनैव विशिष्टेन पदेन सा आकांक्षा शान्ता भवति, नान्यथा। किं तद् विशिष्टं पदं? यथा तावत् यदा प्रोच्यते रामः, किं वा प्रोच्यते गच्छति। गच्छति इति पदोच्चारणे कृते आकांक्षा तावत् कालं शान्ता न भवति यावत् कालं कर्तृपदं नोच्यते। गच्छति रामः तदा आकांक्षा शान्ता भवति। तथैव यदा प्रोक्तं घटः, तर्हि आकांक्षा भवति कीदृशः? तर्हि सेयम् आकांक्षा नीलः इति पदोच्चारणे कृते स शान्ता भवति। तर्हि नीलः घटः इति यदा प्रोच्यते तदानीम् आकांक्षा शान्ता भवति। अत एव एषा आकांक्षा एव शाब्दबोध प्रयोजिका भवति, संसर्गान्वय बोध प्रयोजिका भवति। तर्हि यदि इयम् आकांक्षा संसर्गान्वय बोध प्रयोजिका, तर्हि कीदृशी आकांक्षा? कस्य पदस्य केन पदेन आकांक्षा विद्यते इति अवगन्तव्यं। तदेव उच्यते। अभेद रूप संसर्ग भाने कीदृशी आकांक्षा अपेक्षिता भवति उच्यते। अभेदश्च प्रातिपदिकार्थे स्वसमान विभक्तिकेन स्वाव्यवहित पूर्ववर्तिना च पदेन उपस्थापितस्यैव संसर्ग मर्यादया भासते। तत्र नियमः कृतः। अभेदस्तावत् स्व प्रातिपदिकार्थे, प्रातिपदिकार्थे पूर्वं प्रतिपादितम् आसीत्, एक पदार्थे अर्थात एक पदार्थानुयोगिकः, तथैव प्रातिपदिकार्थानुयोगिकः यः अभेदः कस्य भवति? षष्ठी विद्यते। षष्ठी भवति प्रतियोगिकत्वार्थिका, प्रतियोगित्वार्थिका अर्थात प्रातिपदिकार्थानुयोगिका स्वसमान विभक्तिक पदोपस्थाप्य अर्थ प्रतियोगिका। सः प्रातिपदिकार्थानुयोगिकः पुनश्च स्वसमान विभक्तिक पदार्था प्रतियोगिकः अभेदः संसर्ग मर्यादया भासते। अथ च यतोहि तत्र द्वितीयोऽपि विकल्पः प्रदत्तः अस्ति। प्रातिपदिकार्थानुयोगिकः स्वाव्यवहित पूर्ववर्ती पदोपस्थाप्य प्रतियोगिकः अभेदः संसर्ग मर्यादया भासते। अर्थात केवलम् एतादृशं स्थलद्वयमेव भवितुमर्हति यत्र अभेदस्य संसर्ग मर्यादया भानं भवति।
किंचिद अन्य तादृशं स्थलं न भवितुमर्हति यत्र अभेदस्य संसर्गमर्यादया भानं भवेत्। तदेव उक्तम् अभेदश्च प्रातिपदिकार्थे स्वसमानविभक्तिकेन स्वाव्यवहित पूर्ववर्तिना च पदेन उपस्थापितस्यैव एव पदार्थः आगतः अन्ययोग व्यवच्छेदार्थकः। अर्थात अन्यत्र कुत्रचिदपि अभेदः संसर्गमर्यादया न भासते। तर्हि इममेव अर्थं प्रतिपादयितुम् एव पदम् अत्र योजितमस्ति। तथा च अवगन्तुं शक्यते नीलो घटः इति गृहीतम्, तत्र प्रातिपदिकं भवति घट इति प्रातिपदिकम्। घटरूप प्रातिपदिकार्थे घटं यत् प्रातिपदिकं घटपदं यत् प्रातिपदिकम् अस्ति तस्य यः अर्थः घटरूपः अर्थः, तस्मिन् घटरूपे अर्थे अभेदः भासते। कस्य अभेदः भासते? घट पद समान विभक्तिक नीलपदोपस्थाप्यस्य नीलस्य अभेदः भासते। अवगतं वा? पुनश्च अपरं स्थलं भवति नीलघटः इति पदं, समस्तं पदम्। एकं व्यस्तं स्थलं गृहीतम्, अपरं समस्तं स्थलं गृहीतम्। तर्हि नीलघटः इति पदं यदा धृतं तर्हि प्रातिपदिकार्थः भवति घटरूपः। घटं घट इति प्रातिपदिकः, घट इति प्रातिपदिकम्, तस्य अर्थः घटरूपः अर्थः, तस्य अर्थः घटरूपः अर्थः। तर्हि घटरूपः यः अर्थः तस्य तदनुयोगिकः अथ च घटाव्यवहित पूर्ववर्ती यत् पदं नीलपदं तदर्थ प्रतियोगिकः अभेदः संसर्गमर्यादया भासते। तर्हि अत्रापि काचित् समस्या नास्ति, सुस्पष्टं भवति। अभेदश्च प्रातिपदिकार्थे स्वसमान विभक्तिकेन स्वाव्यवहित पूर्ववर्तिना च पदेन उपस्थापितस्यैव संसर्गमर्यादया भासते। तत्र उदाहरणमपि प्रदत्तं, यथा नीलो घटः। नीलो घटः इत्यत्र नील प्रतियोगिकः घटानुयोगिकः अभेद संसर्गः संसर्गमर्यादया भासते। तथैव नीलघटमान इत्यत्रापि नील प्रतियोगिकः घटानुयोगिकः अभेद संसर्गः संसर्गमर्यादया भासते। तत्र एवं प्रधानस्य किमौचित्यम्? एवं विशेषणेन कस्य व्यवच्छेदः अपेक्षितः? तद्वदति ग्रन्थकारः, न तु विरुद्ध विभक्तिमत् पदार्थस्य, विरुद्ध विभक्तिमत् पदार्थस्य अभेदः संसर्गमर्यादया न भासते। अर्थात विरुद्ध विभक्तिमत् पदोपस्थापितः यः अर्थः तस्य अर्थस्य अभेदः संसर्गमर्यादया नैव भासते। कुतो न भासते? कुतः एषः नियमः न स्वीक्रियते? अनुभवानुसारिणी एव व्यवस्था स्वीकर्तव्या। कुतः एतादृशः नियमः? तत्र कारणं ब्रवीति ग्रन्थकारः, यत् तथा कस्यचिदपि अनुभवः न भवति, तादृशः अनुभवः नास्ति प्रामाणिकानां। तथा हि नीलस्य घट इत्यादौ नीलघटाभेदान्वयबोधस्य सर्वानुभव विरुद्धत्वात्। यथा नीलस्य घटः इति वाक्यं प्रयुज्यते तर्हि नीलघटाभेदान्वयबोधः नैव कस्यचिदपि अनुभवसिद्धः। अतएव समान विभक्तिक पदोपस्थाप्यः यः अर्थः स अर्थ एव तदर्थ प्रतियोगिकः एव अर्थः संसर्गः अभेदः संसर्गमर्यादया भासते। तर्हि नीलो घटः इत्यत्र तु नीलं घटम् इत्यत्र तु नीलघटयोः अभेदान्वयबोधः भवति, परन्तु नीलस्य घटः इत्यत्र तु अभेदान्वयबोधः न भवति।
तदेवाह नीलस्य घट इत्यादौ नीलघटाभेदान्वयबोधस्य सर्वानुभव विरुद्धत्वात् स्वसमान विभक्तिकत्वं च यतोहि अत्र प्रोक्तमस्ति स्वसमान विभक्तिकेन स्वसमान विभक्तिक पदोपस्थाप्यस्य तर्हि स्वसमान विभक्तिकत्वमपि परिष्कर्तव्यम् स्वसमान विभक्तिक पदार्थः कः भवति स्वसमान विभक्तिकत्वं कीदृशं ग्राह्यम् इति प्रश्नः तत्रोच्यते स्वसमान विभक्तिकत्वं च स्वप्रकृतिक विभक्ति सजातीय विभक्तिकत्व स्वप्रकृतिक विभक्ति स्वं प्रकृति यस्य यस्याः स्वं प्रकृति यस्याः विभक्तेः सा विभक्तिः भवति स्वप्रकृतिक विभक्तिः तादृश विभक्ति सजातीया या विभक्तिः सा विभक्तिः अस्ति यस्य सः भवति विभक्ति कः सः भवति सजातीय विभक्ति कः तथा च पश्यतु उदाहरणमादाय नीलो घटः इत्यत्र स्वं पदेन घटपदं गृहीतम् स्वं प्रकृतिः यस्याः विभक्तेः स्वं घटः घटः प्रकृतिः घटः नाम घटपदम् स्वं घटपदं घटपदं प्रकृतिः यस्याः विभक्तेः कस्याः विभक्तेः प्रकृतिः भवति घटपदं सुविभक्तेः प्रकृतिः तर्हि घट प्रकृतिक विभक्तिः भवति सुविभक्तिः सुविभक्ति सजातीया या विभक्तिः सा विभक्तिः भवति सुविभक्तिः तादृश सुविभक्तिकत्वं कुत्र विद्यते नीलपदे विद्यते अतएव नीलपदोपस्थाप्यः यः अर्थः तादृश अर्थ प्रतियोगिकः संबंधः अभेदः संसर्ग मर्यादया भासते काचित् समस्या नास्ति तर्हि नील प्रतियोगिकः घटानुयोगिकः अयं संबंधः अभेद रूपः संबंधः संसर्ग मर्यादया भासते अवगतम् पुनश्च नीलघटमान इति यदा प्रोच्यते तस्य तु विषये नैव प्रोक्तम् यतोहि किं प्रोक्तमस्ति स्वप्रकृतिक विभक्ति स्वसमान विभक्तिक पदोपस्थाप्यः यः अर्थः भवति तस्य अर्थस्य संबंधः अभेद संबंधः संसर्ग मर्यादया भासते किं वा स्वाव्यवहित पूर्ववर्ती पदोपस्थाप्यस्य संबंध अभेद संबंधः संसर्ग मर्यादया भासते तर्हि उभयत्रापि काचित् समस्या नास्ति तर्हि अनया रीत्या स्वसमान विभक्तिकत्वं परिष्कृतं स्वसजातीय विभक्ति सजातीय विभक्तिकत्वं परन्तु साजात्यं केन रूपेण ग्राह्यम् इत्यपि विवेचनीयम् यतोहि पदत्वेन साजात्यं गृह्यते चेत् तर्हि सर्वत्रापि साजात्यं विद्यते सुप्त्वेन साजात्यं गृहीतं चेत् तर्हि सर्वापि विभक्तिः सुपद सजातीया भवति यतोहि सुप्तं तु सर्वस्यामपि विभक्तौ विद्यते सावपि विद्यते सुपि अपि विद्यते न्या अपि विद्यते सर्वत्रापि विद्यते आमि अपि विद्यते तर्हि सर्वत्रापि साजात्यं विद्यते यदि सुप्त्वेन साजात्यं गृह्यते चेत् अतएव साजात्यं केन रूपेण ग्राह्यम् इत्यपि परिष्कर्तव्यम् तदेव उच्यते साजात्यं च विभक्ति विभाजक प्रथमात्वादिना तत्रापि तत्र केवलं यमेव समस्या विद्यते इति न अपितु केचन तादृशाः अपि प्रयोगाः भवन्ति यत्र विशेष्य विशेषणवाचकपदयोः समान विभक्तिकत्वं न भवति समान वचनकत्वं न भवति
समान विभक्तिकत्वं तु भवति परन्तु समान वचनकत्वं न भवति। यथा वेदाः प्रमाणं, तर्हि वेदाः इत्यत्र बहुवचनं, प्रमाणम् इत्यत्र एकवचनं। वेदपदोत्तरं जस विभक्ति, प्रमाणपदोत्तरं सुविभक्ति। तर्हि यदि सुप्त्वेन साजात्यं गृह्यते चेत् तर्हि सुपदस्य साजात्यं सर्वत्रापि विभक्तौ समागच्छति। यदि सुत्वेन साजात्यं गृह्यते तर्हि सुत्वेन साजात्यं गृहीतं चेत् जस्त्वेन साजात्यं गृहीतं चेत् तर्हि वेदाः इत्यत्र वेदपदोत्तरं या जस विभक्तिः तस्याः जस विभक्तेः सजातीया विभक्तिः जस विभक्तिरेव भवितुमर्हति, सुविभक्तिस्तु नैव भवितुमर्हति। तर्हि वेदानुयोगिक प्रमाण प्रतियोगिक अभेद संसर्गस्य संसर्ग मर्यादया भानं न भवेत्। तर्हि इमां समस्यां दृष्ट्वा ग्रंथकारः वदति यत् साजात्यं, तर्हि इदं समस्याद्वयमपि समाधातव्यम्। अतएव ग्रंथकारः वदति यत् विभक्ति विसाजात्यं च विभक्ति विभाजक प्रथमात्वादिना ग्रहे। विभक्ति विभाजकं यत् प्रथमात्वादिकम् अस्ति तेन रूपेण साजात्यं ग्राह्यम्। तथा च पश्यतु, समानानुपूर्वीकत्वरूपं साजात्यं नैव गृहीतं भवति। यतो हि समानानुपूर्वीकत्वं साजात्यं यदि गृहीतं चेत् तर्हि वेदाः इत्यत्र वेदपदोत्तरं या जस विभक्तिः सा या जस विभक्तिः तस्याः विभक्तेः सजातीया विभक्तिः प्रमाणपदोत्तरं विद्यमाना सुविभक्तिर्न भविष्यति। तर्हि प्रमाण वेदयोः मध्ये अभेद संसर्गः संसर्ग मर्यादया भासितुं नैवार्हति। नैव यदि समानुपूर्विकत्वं साजात्यं गृहीतं चेत् तदा। अतएव प्रोक्तं समानानुपूर्विकत्वं साजात्यं नैव ग्राह्यं, सामान्यतया सुप्त्वादिनापि साजात्यं नैव ग्राह्यं। किं तर्हि विभक्ति विभाजको यो धर्मः प्रथमत्वादिरूपः धर्मः तेन रूपेण साजात्यं ग्राह्यम्। विभक्ति विभाजक प्रथमात्वादिना साजात्यं ग्राह्यम्, समानानुपूर्वीकत्वं साजात्यं नैव ग्राह्यम्। विभक्ति विभाजक प्रथमात्वादिना साजात्ये गृहीते वेदाः प्रमाणम् इत्यत्रापि साजात्यं गृहीतं भवति, साजात्यं प्रतिपादितं भवति। तथा च पश्यतु, स्वसमान विभक्तिक पदोपस्थाप्यस्यैव अभेद संसर्गः भासते इति प्रतिपादितमस्ति। तर्हि स्वं पदेन विशेष्यवाचकं पदं गृहीतं, स्वप्रकृतिक विभक्तिः वेद प्रकृतिक स्वप्रकृतिक विभक्तिः का विभक्तिः जस विभक्तिः। तादृश जस विभक्ति सजातीया विभक्ति भवति, जस विभक्ति औविभक्ति सुविभक्ति। कुतः एतासु त्रिष्वपि विभक्तिषु साजात्यं गच्छति। किं कारणं? कारणमिदं यत् एतासु त्रिष्वपि विभक्तिषु प्रथमात्वं विद्यते, तेनैव रूपेण साजात्यं धर्तव्यम्। तर्हि स्वप्रकृतिक विभक्ति सजातीया विभक्तिः भवति सुविभक्तिः, तादृश सुविभक्तिकत्वं प्रमाणपदे आयाति। अतएव प्रमाणपदोपस्थापिता या अर्थः तदृश तादृशार्थ प्रतियोगिकः अभेदः वेदानुयोगिकः संसर्ग मर्यादया भासते। तथा च वेदानुयोगिकः प्रमाण प्रतियोगिकः अभेद संसर्गः संसर्ग मर्यादया भासते, काचित् समस्या नास्ति इति अवगतम्। तदेवाह साजात्यं च विभक्ति विभाजक प्रथमात्वादिना न तु समानानुपूर्वीकत्वं साजात्यं। कुतस्तावत् समानानुपूर्वीकत्वं साजात्यं नैव गृह्यते।
तत्र कारणं प्रतिपादितं ग्रन्थकृता यत् वेदाः प्रमाणं शतं ब्राह्मणाः तर्हि एकं वाक्यमस्ति वेदाः प्रमाणं द्वितीयं वाक्यं भवति शतं ब्राह्मणाः तर्हि शतं ब्राह्मणाः इत्यादौ अन्वयबोधानुपपत्तेः यदि तावत् समानानुपूर्वीकत्वं साजात्यं गृहीतं स्यात् तर्हि वेदाः प्रमाणम् इत्यत्र वेदानुयोगिकः प्रमाणप्रतियोगिकः अभेदसंसर्गः संसर्गमर्यादा न भासेत परन्तु वेदानुयोगिकः प्रमाणप्रतियोगिकः अभेदसंसर्गः संसर्गमर्यादया भासते अस्माद्धेतोः तथा साजात्यं परिष्कर्तव्यं यथा तत्रापि अभेदान्वयबोधः संभवेत् अभेदस्य संसर्गमर्यादया भानं सम्यक् भवेत् सुकरं भवेत् अतएव तथा परिष्कृतम् अनयैव रीत्या एकम् अपरमपि उदाहरणं भवति शतं ब्राह्मणाः तत्र पश्यतु शतम् इत्यत्र एकवचनं विद्यते ब्राह्मणः इत्यत्र तु बहुवचनं विद्यते ब्राह्मणपदार्थस्य विशेष्यत्वं शतपदार्थस्य विशेषणत्वं तर्हि अर्थः शाब्दबोधः कीदृशः भवति शतसंख्याका भिन्नाः ब्राह्मणाः संख्याकाः ब्राह्मणाः अर्थात शतसंख्याका भिन्नाः ब्राह्मणाः तर्हि पश्यन्तु शतं ब्राह्मणाः इति प्रोक्तं ब्राह्मणपदोच्चारितः ब्राह्मणपदोपस्थापितः यः अर्थः ब्राह्मणरूपः अर्थः तादृश अर्थानुयोगिकः शतसंख्याक प्रतियोगिकः यः अभेदः सः संसर्गमर्यादया भासते तर्हि यदि साजात्यम् अनया रीत्या परिष्कृतं न स्यात् यदि साजात्यं समानानुपूर्वीकं कत्वरूपं गृहीतं स्यात् तर्हि स्वं नाम ब्राह्मणपदं ब्राह्मणप्रातिपदिकं स्वपदेन गृहीतं तर्हि स्वप्रकृतिका विभक्तिः भवति जसविभक्तिः जसविभक्ति समानानुपूर्वीका विभक्तिः जसविभक्तिरेव भवितुमर्हति तादृश जसविभक्तिकत्वं तादृश जसविभक्तिप्रकृतित्वं शतपदे नास्ति तर्हि शतपदोपस्थापितः यः अर्थः तादृश अर्थ प्रतियोगिकः अभेद संसर्गः संसर्गमर्यादया नैव भासेत अतएव अत्रापि संसर्गमर्यादया भानं भवेत् इति धिया अत्र एवं प्रतिपादितं यत् स्वप्रकृतिक विभक्ति सजातीय विभक्तिकत्वम् इत्यत्र साजात्यं विभक्ति विभाजक प्रथमात्वादिना ग्राह्यम् तर्हि विभक्ति विभाजक प्रथमात्वादिना यदा साजात्यं गृह्यते तदा ब्राह्मण पदोत्तरं या विभक्तिः जस विभक्तौ या धर्मः विद्यते विभक्ति विभाजकः धर्मः प्रथमात्वरूपः धर्मः तादृश धर्मस्तु सुविभक्तावपि विद्यते जस विभक्तावपि विद्यते अविभक्तावपि विद्यते अतएव एतेषु त्रिष्वपि साजात्यं समागच्छति अतएव शतं ब्राह्मणाः इत्यत्र शाब्दबोध अभेदान्वयबोधे काचिदपि समस्या नास्ति तर्हि एवं अत्र प्रतिपादितम् अग्रे तु कश्चन प्रश्नः समुपस्थाप्यते स प्रश्नः अग्रे आगामि दिने करिष्यते अद्य तु तस्य करणे समयः न भवति यदि कश्चन प्रश्नः अस्ति कस्यचित् तर्हि सः प्रष्टुमर्हति
नीलघट इति यत्र समस्तः प्रयोगः अस्ति तत्र हाँ प्रातिपदिकं किं भवति? नीलघट इति उत घट इति? हाँ तत्र नीलघटः इति यदा प्रयुज्यते तदा वैयाकरणदृशा दिशा प्रातिपदिकं नीलघटः इति नीलघटपदं भवति। यतो हि वैयाकरणास्तावत् प्रातिपदिकविधायकं सूत्रद्वयं स्वीकुर्वन्ति। अर्थवदधातुरप्रत्ययः प्रातिपदिकं पुनश्च कृत्तद्धित समासाश्च। परन्तु अत्र न्यायदृशा अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति यत् प्रतिपादितमस्ति तदेव प्रातिपदिकविधायकं सूत्रं स्वीकृतं भवति। कृत्तद्धित समासाश्च इति प्रातिपदिकविधायकं सूत्रं तथा स्वीकृतं न भवति। अतएव नीलघटः इत्यत्र किं वा नीलघटमान इत्यत्र घटस्यैव प्रातिपदिकार्थता घटस्यैव प्रातिपदिकता भवति, घटपदार्थस्य प्रातिपदिकार्थता भवति। तत्र च नीलपदार्थः अभेदेन अन्वेति। तत्र इदमपि अवगन्तव्यम्। अतएव वैयाकरणाः अपि व्यपेक्षावादिनः एकार्थी भाववादिनः इति प्रतिपादिताः भवन्ति। तर्हि व्यपेक्षावादित्वं नाम समुदाय अवयव शक्त्या एव निर्वाहे समुदाय शक्ति स्वीकारे किमपि प्रयोजनं नास्ति। अवयव शक्त्या तर्हि पश्यतु कृत्तद्धित समासाश्च यदा प्रतिपादितमस्ति तर्हि समस्तं कीदृशं पदं समस्तस्य अर्थवत्वम् अपेक्षितम् अस्ति न वा? यदि समस्तस्य अर्थवत्वम् अपेक्षितं भवति तर्हि अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेनैव सूत्रेण तस्य प्रातिपदिकसंज्ञा भवितुमर्हति। तत्र वैयाकरणाः एवमपि वदन्ति समासग्रहणं तु नियमार्थं भवति, तेन वाक्यस्य पदसंज्ञा न भवेत्। यतो हि वाक्यमपि अर्थवत् भवति, वाक्यस्यापि अर्थवत्वं भवति, परन्तु वाक्यं यदर्थवत् भवति तत् प्रत्ययः न भवति। तद्वाक्यं प्रत्ययभिन्नमपि अस्ति, प्रत्ययान्तभिन्नमपि अस्ति। कुतः? यदा रामः गच्छति इति प्रयुज्यते तर्हि गम धातोः अनन्तरं यत्ति पदं समायाति, गम धातोः अनन्तरं यत्ति पदं समायाति, सा विभक्तिः वाक्येन नैव समागता विद्यते। अतएव गच्छति इति तु प्रत्ययान्तम् अस्ति, किन्तु रामः गच्छति इति प्रत्ययान्तं न भवति। अतएव वैयाकरणाः अपि एवं वदन्ति यत् वाक्यस्य पदसंज्ञा मा भूत्, एतदर्थं समासग्रहणं तत्र कृतमस्ति। अतएव न्यायदिशा तु अनया रीत्या एव प्रातिपदिकत्वम् अवगन्तव्यम्। अवगतं वा? तत्रैव विरामः क्रियते। श्वः मिलामः। प्रणाम गुरुजी। नमस्ते। स्थापकाय च धर्मस्य